व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य तृतीयाध्यायस्य प्रथमपादस्य विषये विचारः चलति। अद्य सूत्रं वर्तते कर्मवत् कर्मणा तुल्यक्रिया इति सूत्रस्य तावत् काशिका ग्रन्थे कीदृशः विचारः वर्तते तद्विषये वयं विचारयामः। अत्र काशिकाकारः एतस्य व्याख्यानं करोति यत् कर्मणि पूर्वं तत्र कर्मवत् कर्मणा तुल्यक्रिया एतस्य व्याख्यानम् अपि विदधाति। कर्मणि क्रिया कर्म, अत्र कर्मणि क्रिया कर्म कर्मस्थया क्रियया तुल्यक्रिया कर्ता कर्मवत् भवति। कर्मणि कर्म इति कर्मणि इत्यनेन यत् तुल्यक्रिया इति इत्यस्य विग्रहविषये तत्र चिन्तयति। कर्मणि क्रिया इति कर्मक्रिया, कर्मणि क्रिया इति कर्मक्रिया, तस्य अर्थः भवति कर्मस्थया क्रियया। तो कर्मणि क्रिया इत्यस्य कर्मस्थया क्रियया तुल्यक्रिया कर्ता, तुल्या समाना क्रिया यस्य, तत्र सादृश्यं केन भवति? कर्मणा क्रियया। तो क्रियया कर्मस्थया क्रियया तुल्यक्रिया यः कर्ता, सः कर्ता कर्मवद् भवति, अर्थात तस्य कर्मद्भावः भवति। कर्मद्भाव अर्थात कर्मणि लकारे सति यानि कार्याणि भवन्ति तानि अत्र कर्तरि लकारेपि भवन्ति। यदा कर्मस्थया क्रियया कर्ता तुल्यक्रिया भवति। अग्रे तत्र विचारयन् पुनः व्याख्याति काशिकाकारः यस्मिन् कर्मणि कर्मभूतेऽपि तद्वत् क्रिया लक्ष्यते। यस्मिन् कर्मणि कर्तृभूतेऽपि तद्वत् क्रिया लक्ष्यते। यथा कर्मणि सकर्ता कर्मवत् भवति कर्माश्रयाणि कार्याणि प्रतिपद्यते। तो यथा तत्र कर्मणि लकारे सति यानि कर्माश्रयाणि कार्याणि भवन्ति तथा सः कर्ता कर्माश्रयाणि कार्याणि प्रतिपद्यते। कर्तर्षप् इति कर्तृग्रहणम् इहानुवृत्तं प्रथमया विपरिणम्यते। यद्यपि अत्र कर्तृपदं नास्ति, किन्तु एतस्मिन् सूत्रे पूर्वपठितं यत् सूत्रं वर्तते कर्तर्षप्, तस्मात् कर्तर्षप् इति सूत्रादेव अत्र तस्य कर्तरि दिवादिभ्यासन
इत्यादि सर्वेषु सूत्रेषु कर्तरि इति पदस्य अनुवृत्तिर्भवति। अत्र च अत्रापि भवति, किन्तु अत्र कर्तरि इति पदं यद अनुवृत्तम इह वर्तते सः यद्यपि सप्तम्यन्तं पदं तद्वर्तते तथापि यत् प्रथमया विपरिणम्यते, प्रथमान्तत्वेन तस्य विपरिणामः भवति। अत्र कानि कानि कार्याणि भवन्ति कर्मद्भावे सति तदा उच्यते यक् आत्मनेपदं चिणवद्भावः। एते तत्र कार्यविशेषाः तत्र भवन्ति कर्मद्भावे सति। यथा प्रयोगः वर्तते विद्यते काष्ठं स्वयमेव। अत्र विद् धातोः कर्तव्यकारः भवति। तो सौकर्यातिशय द्योतनाय कर्मणः कर्म अत्र वर्तते काष्ठम्। तो काष्ठ रूपस्य कर्मणः सौकर्य द्योतनाय अत्र किं भवति कर्मोत्कर्मणा तुल्यक्रिया इति सूत्रेण कर्मोद्भावः भवति। तो कर्मोद्भावे सति भावकरणो इत्यनेन आत्मनेपदं भवति। अनन्तरं तत्र शपः प्रबाध्य शपं प्रबाध्य अत्र यज् विधीयते तेन भिद य ते इति भवति। भिद्यते इति रूपं सिद्ध्यति इति तु तत्र लटि लकारे। लुङ् लकारे अत्र चिणवद्भावात् अत्र चिण् भवति तेन अभेदि इति रूपं जायते। तो एवं एतानि कार्याणि अत्र भवन्ति। यगात्मनेपद चिणवद्भावः तेन भिद्यते काष्ठं स्वयमेव अभेदि काष्ठं स्वयमेव कारिष्यते कटः स्वयमेव। अत्र चिणवद् इट् भवति। चिणवद् इटः सत्त्वात् अत्र वृद्धौ सत्यां कारिष्यते कटः स्वयमेव इति रूपम् अत्र भवति। एवं भूतानि कार्याणि अत्र प्रवर्तन्ते। वत् करणं स्वाश्रयमपि यथा स्यात्। वत् करणम् अत्र वर्तते स्वाश्रयमपि यत् कार्यं तत्तु भवत् तदपि भवति। यथा भिद्यते कुशूलेन अत्र अकर्मकाणां भावे लः सिद्धः भवति। लिष्याशिष्यं इति द्विलकारकः निर्देशः अत्र कथ्यते। लिङ् इति लिङ्गाशिष्यं द्विलकारकः निर्देशः। तत्र लानुवृत्तेः लान्तस्य कर्ता कर्म भवति कुशूलात् द्वितीया न भवति। अत्र लकारस्य अनुवृत्ते स लान्तस्य कर्ता कर्मवत् भवति। तेने भिद्यते कुशूलेन यतोहि अत्र भिद्यते कुशूलेन अत्र कर्मभावस्य कर्मभावात् अत्र एवं भवति। अत्र कुशूलात् अत्र द्वितीया न भवति। कुशूलस्य तत्र कर्तृत्वेन विवक्षितत्वात्। कर्मण इत्यस्य कथनं किं वर्तते? तुल्यवत् कर्ण तत्र कर्मवत् कर्मणा तुल्यक्रिया कर्मणा इति कथम्? अत्र कर्मणा इत्यस्य कथनात् करणाधिकरणाभ्यां तुल्यक्रियस्यमाभूत्। तो करणेन यस्य तुल्यक्रियात्वं वर्तते अधिकरणेन वा तुल्यक्रियात्वं वर्तते तत्र कर्मद्भावः न भवेत् इति कृत्वा अत्र कर्मणा इत्युक्तं वर्तते। यथा साधु असि छिनत्ति अत्र असि निष्ठं यत् करणं तत् सौकर्यातिशयेन तत् कर्तृत्वेन विवक्षितं भवति। तेन अत्र असिः यः वर्तते तत्र कर्तृत्व विवक्षायां अत्र किं भवति? अत्र करणेन कर्तुः तुल्यक्रियात्वं वर्तते। अतः अत्र कर्मोद्भावः न भवति। तेन साधु असि छिनत् इत्येव भवति। साधु असिना छिद्यते इति न भवति।
एवं साधु स्थाली पचति, स्थाल्यां पचति इति विग्रहः वर्तते। देवदत्तः स्थाल्यां पचति, स्थाल्याम् ओदनं पचति वा, किन्तु अत्र सौकर्यात् विषयः स्थाल्याः द्योत्यते। फलतः अत्र अधिकरणेन तुल्यक्रियात्वं वर्तते कर्तुः। फलतः अत्र कर्मणा तुल्यक्रियत्वाभावात् कर्तुः अत्रापि करोद्भावः न भवति। तेन साधु स्थाली पचति इत्येव रूपं भवति, स्थाली पच्यते इत्यादि रूपं भवति। अग्रे तत्र विचारेण वदति अयं काशिकाकारः धात्वधिकारात् समाने धातौ कर्मोद्भावः। धातोः इत्यधिकारस्य सत्त्वात् यथा पूर्वमुक्तम् अस्माभिः, अत्र धातोः इत्यनुवृत्तिः वर्तते। कस्मात् सूत्रात् धातुः इत्यनुवृत्तिः वर्तते? तत्र पूर्वमेव उक्तम् आसीत्, यतोहि इतः प्राक् अत्र सूत्रं वर्तते अत्र धातोः कर्मणः समानकर्तृकादिच्छायां सन्, धातोः कर्मणः समानकर्तृकादिच्छायां सन् इत्यस्मात् सूत्रात् अत्र सर्वेषु सूत्रेषु तत्र धातोः इत्यनुवृत्तिः भवति सर्वत्र। यतोहि तदेव तस्मादेव सूत्रात् अत्र न एवं तत्र धातोरेकाचो हलादे क्रिया संव्यवहारे, क्षम्यतां, धातोरेकाचो हलादे क्रिया संव्यवहारे यङ् इति सूत्रात् अत्र सर्वधातु इत्यनुवृत्तिर्भवति। अत्र तस्मादेव सूत्रात् अत्र अनुवृत्तिर्भवति। अतएव धात्वधिकारात् समाने धातौ करोद्भावः, भिन्नः धातुः न भवेत्। यदा इह न भवति, पचति ओदनं देवदत्तः राध्यत्योदनः स्वयमेव। अत्र पच धातुः वर्तते, राध धातुः वर्तते, उभयत्र अत्र धातुभेदः वर्तते। समान धात्वधिकारः न, अत्र धात्वधिकारः तत्र समान धातुत्वं नास्ति, भिन्न धातुत्वं वर्तते। अतः अत्र धातोः भिन्नत्वात् कर्मोद्भावः न भवति। अग्रे तत्र विचारेण कथयति यत् कर्मस्थभावकानां कर्मस्थक्रियाणां च कर्ता कर्म भवति, न तु कर्तृस्थभावकानां कर्तृस्थक्रियाणाम्। अर्थात् एवं भूतः यः धातुः यत्र कर्मस्थक्रिया भवति, अर्थात् क्रियायाः तत्र स्वरूपं कर्मणि द्योत्यते, कर्मणि तस्य प्रकाशनं भवति, कर्मणि किमपि क्रियते। यत्र कर्मणि क्रिया स्वरूपं भवति सा क्रिया कर्मस्थ क्रिया भवति। यत्र कर्तरि स्वरूपं भवति सा क्रिया तत्र कर्तृस्थ क्रिया भवति। तो कर्मस्थ भावकानां कर्मस्थ क्रियाणां च कर्ता कर्म भवति। कर्मस्थ भावकाः याः कर्मस्थ क्रियाः सन्ति तत्र कर्मोद्भावः भवति। तो कर्मस्थ भावकानां कर्मस्थ क्रियाणां यः कर्ता सः कर्मोद्भावं लभते, किन्तु कर्तृस्थ भावकानां कर्मस्थ क्रियाणां च यः कर्ता वर्तते तत्र कर्मवद्भावः न भवति इति निश्चप्रचम्। कारिकापि वर्तते तथा। कर्मस्थः पचतेर्भावः कर्मस्था च भिदेः क्रिया मासासि भावः कर्तृस्था च गमेः क्रिया। अर्थात कर्मस्थ भावकाः क्रियाः सन्ति यथा पच धातु, इयं क्रिया कर्मस्थ भाव क्रिया वर्तते।
एवं कर्मस्थ क्रिया वर्तते अत्र भिद धातु भिनत्ति अत्र भिद धातु कर्मस्थ क्रिया वर्तते कर्मस्थ भाव क्रिया वर्तते पच धातु कर्तृस्था क्रिया वर्तते मासासि भाव मासासि भाव अर्थात तत्र मासमास्ते एव रूपेण यत्र स्वरूपं वर्तते मासासि भावः अत्र कर्तृस्थः तत्र कर्तृस्थ भावः भवति कर्तृस्था च क्रिया भवति गम क्रिया देवदत्तः ग्रामं गच्छति गमनक्रिया तो एषु स्थलेषु तत्र कर्मोद्भावः न भवति न एवं तत्र कर्मस्थ क्रिया या वर्तते तत्र कर्मस्थ क्रिया कर्मस्थ भावः यत्र भवति तत्र तु कर्मोद्भावः भवति किन्तु कर्तृस्थ भावः यत्र वर्तते कर्मस्थ क्रिया च यत्र वर्तते तत्र कर्मवद्भावः न भवति एवं रूपेण चिन्तनम् अत्र काशिका ग्रन्थे काशिकाकारेण तत्र विहितं वर्तते अग्रे अत्र भाष्यकारः अत्र किं चिन्तयति इति तावत् विचारयामः भाष्यकारः अत्र पूर्वमेव विचारयन् जिज्ञासते वत् करणं किमर्थम् कर्मवत् इति कर्मणा तुल्यम् इति कर्मवत् अत्र वत् करणं किमर्थं वर्तते यतोहि वत् करणं विनापि परार्थे शब्द प्रयोगात् तदर्थ लाभः भवति एव फलतः अत्र वत् करणं किमर्थम् अत्र वर्तते अत्र तेन तुल्यं क्रिया चेत् वति इति सूत्रेण कर्म शब्दात् वति प्रत्यये कृते सति कर्मवत् इत्यर्थः अत्र निष्पद्यते शब्दः निष्पद्यते उपवेय तत्र प्रथमादर्शनात् अत्रापि तथा भवति यतोहि कर्ता इत्यस्य अनुवृत्तिर्भवति कर्तरि इत्यस्य प्रथमान्तत्वेन विरम्यते तुल्यक्रियाकर्ता अत्र कर्मवत् लभते कर्मणा तुल्यक्रिया कर्ता कर्मवत् भावं लभते इत्यर्थः अत्र कर्मणा इति पारिभाषिकस्य कर्मणः ग्रहणम् अत्र वर्तते तेन यतोहि कृत्रिमत्वात् सामर्थ्याच्च कृत्रिमा कृत्रिमो कृत्रिमे कार्यसम्पत्त्या यदि कर्मशब्दः क्रियावाचकोऽपि वर्तते कर्मवाचकोऽपि वर्तते तो कर्मणा इत्यत्र पारिभाषिकस्य कर्मणः ग्रहणं भवति कृत्रिमा कृत्रिमो कृत्रिमे कार्यसम्पत्त्याः इति नियमस्य सत्त्वात् सामर्थ्याच्च अत्र तुल्यक्रिया इति यः शब्दः वर्तते तुल्यक्रिया इत्येव तावता एव अत्र क्रियया तुल्यत्वस्य लाभः अत्र भवति अक्रियया तुल्य क्रिया तुल्यता न भवति एतस्य समाधानं वदति वत् करणं किमर्थम् इति विषये भाष्यकारः स्वाश्रयमपि यथा स्यात् भिद्यते कुसूलेन इति अकर्मकाणां भावे ल यथा स्यात् तात्पर्य एवं वर्तते सौकर्यातिशयनाय यदा कर्मणा तुल्यक्रिया कर्मद्भावं लभते तत्र वत्करणस्य प्रयोजनं यद् वर्तते यद् धातुः स्वाश्रयमपि यत् कार्यं तदपि भवति कर्मणि लकारे सति यत् यानि कार्याणि तानि तु भवन्ति किन्तु स्वाश्रयमपि यत् कार्यं तत् कार्यं न निषिध्यते वत्करणस्य लाभात् यत् किञ्चित् धर्मादाय एव सादृश्यं गृह्यते तत्र सर्वावयवव्याप्तं किमपि सादृश्यमादाय तथा न भवितुमर्हति एतस्य व्याख्यानं विदधाति
कैयटः सः कथयति असतिवत् करणे कर्तुः कर्मसंज्ञा विज्ञायेत अत्र वत् करणं न स्यात् तर्हि स्वरूपं किं स्यात् कर्म कर्मणा तुल्यक्रिया कर्म भवति कर्मणा तुल्यक्रिया कर्ता कर्म भवति इति स्वरूपं स्यात् तेन कर्मसंज्ञा तस्य भवितुमर्हेत् तत्र ततश्च अकर्मक व्यपदेशाभावात् भावे ल न भवितुमर्हेत् कुत्र वत्करणे तु सति कर्म कार्याणि कर्तुः अतिदिश्यन्ते न तु स्वाश्रय कार्यं निवार्यते इति लाभः भवति तेन भावेपि लकारः सिद्धः भवति भावेपि सिद्धः भवति लादेशेन कर्तुः अनभिधानात् तृतीया भवति तेन भिद्यते कुसूलेन इति जायते अत्र भिद धातुः अत्र असिनाच्छिनत्ति काष्ठम तो यदा अत्र भिद धातुनिष्ठं यत् कर्म तत्र अविवक्षितं भवति तदा भिद धातु तस्मिन् समये तत्र अकर्मकः वा जायते अविवक्षित कर्मत्वात् तेन भिद्यते कुशूलेन इति भवेत् अतएव अत्र कैयटः कथयति लादेशेन कर्तुः अनविधानात् तृतीया भवति भिद्यते कुशूलेन न च असति असत्यवत्करणे लान्तस्य कर्ता इति वक्ष्यमाणेन भावेन सिद्ध्यति अतः वत्करणं न स्यात् वत्करणं विनापि अत्र लान्तस्य कर्ता इति वक्ष्यमाणेन अर्थात् अत्र लः तत्र य न भवति स सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च लकारः भावे कर्तरि च तत्र अकर्मकात् धातोः लकारः भवति एवं रीत्या तथा बोधनात् अत्र भावेपि लः सिद्ध्येत् तदा उच्यते यस्मात् भावे ल विधि लान्तस्य कार्यं स्वाश्रय निवारणं स्यादेव भावे ल विधि लान्तस्य कार्यं यस्मात् भावे ल विधि लान्तस्य कार्यं इति स्वाश्रय निवारणं स्यात् अत वत्करणं विना अतः अत्र वत्करणम् आवश्यकं वर्तते इति सिद्ध्यते एवं वत्करणस्य प्रयोजनं दत्तं किं प्रयोजनं भावे स्वाश्रय कार्यं यथा सा तदर्थम अत्र वत्करणम् आवश्यकम् कर्मणतुल्यक्रिया कर्मणा तुल्यक्रियया कर्मणा इति यत् पदं वर्तते तस्य किं प्रयोजनमस्ति एतस्य प्रयोजनम् अत्र भाष्यकारः वदति अत्र करणाधिकरणाभ्यां तुल्यक्रियाः कर्ता यः स कर्मवन् मा अर्थात कर्मणा तुल्यक्रियाः कर्ता एव कर्मद्भावं लभेत करणेन तुल्यक्रियाः कर्ता अधिकरणेन तुल्यक्रियाः कर्ता स कर्मवद्भावं न लभेत एतदर्थं कर्मणा इति पदं तत्र उक्तं वर्तते यथा साधु असिच्छिनत्ति साधु स्थाली पचति अत्र साधु असिच्छिनत्ति इत्यत्र असि अत्र करणं भवति तेन तुल्यक्रिया अत्र कर्ता वर्तते साधु स्थाली पचति इत्यत्र अधिकरणेन तुल्यक्रिया अत्र कर्ता वर्तते अतः अत्रापि कर्मद्भावः न भवति कर्मणा इत्युक्ते सत्त्वात् इत्थं कर्मणा इति पदस्य प्रयोजनम् अत्र समाहितम् अत्र कैयटः अतीव शोभनं व्याख्यानं विदधाति करणाधिकरणाभ्यां तुल्यक्रियाः यः कर्ता सकर्मन्मा भूत् सात् वशिष्ठिनत्ति साधु स्थाली पचति इति भाष्यग्रन्थस्य यतो हि अत्र आवश्यकतत्त्वानि विवेचितानि सम्यक्तया अतः कैयटग्रन्थोऽपि यत्र
ज्ञातव्यः वर्तते। अतएव सः ग्रन्थः अस्माभिः अत्र विचार्यते। अत्र कामपि जिज्ञासां विदधाति पूर्वं कैयटः ननु करणादि व्यापारः धातुना न अभिधीयते। अर्थात अत्र करण व्यापारः अधिकरण व्यापारः एवं तत्र कर्म कर्तृ भिन्नानां कारकाणां ये व्यापाराः सन्ति ते सर्वेपि व्यापाराः धातुना नाभिधीयन्ते। यदा तु अभिधीयते तदा तेषां कर्तृत्वमेव स्यात्, तेषां करणादिरूपत्वं न भवेत्। यदा इत्थमुच्यते न च कर्तृकर्म व्यतिरेकेण कारकान्तराश्रयणं क्रियाया उपपद्यते। तत्र प्रश्नः भवति कि कर्तृकर्म व्यतिरेकेण अर्थात कर्तृकर्म विना कारकान्तराणाम् आश्रयणम् अर्थात कारकान्तराणां क्रियायाः उपपद्यते। क्रियायाः कारकान्तराश्रयणम् उपपद्यते। तो क्रियायाः तत्र अन्यानि यानि कारकाणि सन्ति तेषां यत् आश्रयणं वर्तते तत् कर्तृकर्म व्यतिरेकेण उपपद्यते। तत् कथं स्यात्? तथा तु भवितुमर्हति। उच्यते नैष दोषः। कथं? यद्यपि करणादि व्यापारः धातुवाच्यः न भवति तथापि स्वव्यापारं कुर्वन्ति। यद्यपि करणादि व्यापारः धातुवाच्यो न भवति तथापि करणादीनि यानि सन्ति तानि स्वव्यापारं कुर्वन्ति। तेन प्रधान क्रियां साधयन्ति। प्रधान क्रिया साधने तेषां कारकान्तराणां योगदानं वर्तते। तत्र अवश्यं तुल्यक्रियत्वं कर्तुः आश्रयितुम् अवस्थान्तरम् अपेक्षणीयं भवति। तेन अवस्थान्तरयुक्तक्रियया तुल्यक्रियः कर्ता तत्र निष्पद्यते। फलतः तस्याम् अवस्थायां कर्मस्थावत् करणाद्यवस्थया अपि आश्रियेरन् प्रधान व्यापारस्य कर्तृकर्मणोरेव स्थितः न तु अवान्तर व्यापारोऽपि तस्य सर्वत्रैव कारके तथा व्यवस्थानात् इति विचारः जाता है। यद्यपि स्वव्यापारे तस्य कर्तृत्वं वर्तते तथापि प्रधान क्रियापेक्ष लब्ध करणादि व्यपदेश वस्तु व्यवस्थित क्रिया तुल्यत्व निवारणाय कर्मणा इत्यस्य ग्रहणम् आवश्यकमेव, अन्यथा तद्बोधः न स्यात्। यद्यपि करणादि व्यापारस्य धातुवाच्यत्वं नास्ति तथापि एतस्मिन् सूत्रे धातुवाच्यत्वस्य शब्देन अनाश्रयणात् वस्तु सद्भावाश्रयणेव तेषां तथा प्रसंगः भवितुमर्हति। साधु स्थाली पचति इत्यत्र स्थाल्या अधिकरणत्वे यादृशी धारण संभावनादि रूपा क्रिया तादृशी एव कर्तृत्वेपि अत्र कर्मवत्वं भवितुमर्हेत्, किन्तु कर्मणा इत्यस्य अत्र कथनात् अधिकरणेन सह तुल्यक्रियाकर्तः न भवति इति कृत्वा अत्र कर्मभावः न भवति। एवं रूपेण अत्र समाधानं दत्तं वर्तते। इत्थं वत्करणस्य प्रयोजनमत्रागतं, कर्मणा इत्यस्यापि प्रयोजनमागतम्, अवशिष्यते तावत् तुल्यक्रिया। तुल्यक्रिया इत्यस्य किं प्रयोजनं? तुल्यक्रिया इति किमर्थं भाष्यकारः जिज्ञासते। कर्मणा इति तृतीया विभक्ति वर्तते।
तुल्य शब्दाध्यायेन तस्य व्याख्यानं तथा भवति। तुल्यक्रियात्वाच्च कर्तुः तुल्यत्वम् इति मादा यत्र प्रश्नः। तो क्रियमाणेऽपि तुल्यक्रियग्रहणे अत्र तथा अतिप्रसङ्गः भवितुमर्हेत्। अतः अत्र तुल्यक्रिया इत्यस्य किं प्रयोजनं वर्तते, किमर्थमत्र तुल्यक्रिया इति शब्दः अत्र प्रयुक्तः वर्तते। उच्यते पचति ओदनं देवदत्तः। देवदत्तः ओदनं पचति। एतस्मिन् वाक्ये अत्र किं स्यात्? अत्र तुल्यक्रिया इति न भवेत् चेत् पचति ओदनं देवदत्तः इत्यत्र सहार्थेऽपि तृतीया भवितुमर्हति। तेन कर्मणा सह यः कर्ता अत्र प्रतिपाद्यते अकर्मनिवृत्त्यर्था अत्र कर्मश्रुतिः आवश्यकी वर्तते। तेन आस्ते शेते इति प्रयोगे तथा न भवति। पचति ओदनं देवदत्तः शेते एवं अत्र स्यात् तुल्यक्रिया। भिन्नक्रिया स्यात् तर्हि न भवितुमर्हति। पचति ओदनं देवदत्तः आस्ते एवमपि स्यात्, तथापि तत्र तुल्यक्रियात्वं न स्यात्। अतः तुल्यक्रियात्वं केवलं पचति ओदनं देवदत्तः एतदेव स्वरूपं यदा वर्तते तदा अत्र साधु ओदनं पचति देवदत्तः तत् देवदत्तेन साधु ओदनं पच्यते इति, ओदनः पच्यते इति स्यात्। तुल्यक्रिया इत्यपि उच्यमानेऽत्र प्राप्नोति। तत्र आक्षेपः वर्तते। तुल्यक्रिया इत्युच्यमानेऽपि अत्र प्राप्नोति। अत्रापि कर्मणा तुल्यक्रिया कर्ता वर्तते। तर्हि अत्रापि तथा भवितुमर्हेत्। अर्थात् अत्रापि तुल्यक्रियात्वस्य सत्त्वात् अत्र कर्मोद्भावः भवेत् इति आक्षेपः। अत्र समाधानं वदति भाष्यकारः। न तुल्यक्रियग्रहणेन समानक्रियत्वम् अभिधीयते, किन्तर्हि यस्मिन् कर्मणि कर्तृभूतेऽपि तद्वत् क्रिया लक्ष्यते यथा कर्मणि सकर्मणा तुल्यक्रिया कर्ता कर्मवत् भवति। अर्थात् तुल्यक्रियग्रहणेन समानक्रियत्वं न अभिधीयते। तुल्यक्रिया इति शब्दस्य समानक्रिया इति अर्थः न भवति। तुल्यक्रियग्रहणेन समानक्रियत्वं न अभिधीयते इति भाष्यकारः समाधानं। तर्हि किम् अभिधीयते? उच्यते यस्मिन् कर्मणि कर्तृभूतेऽपि तदवत् क्रिया। तो कर्तृभूतेऽपि यस्मिन् कर्मणि तदवत् क्रिया लभते, तद्वत् क्रिया लक्ष्यते यथा कर्म। तत्रैव कर्मणा तुल्यक्रिया कर्ता कर्मद्भाव लभते, अन्यत्र न लभते इत्यर्थः। यद्यपि एतत् कथनं तत्र किञ्चित् कठिनं वर्तते। यस्य तात्पर्यमपि अत्र प्रकटनीयं भवति। अतएव कैयटः एतस्य भाष्यग्रन्थस्य सम्यक् व्याख्यानं ददाति। समानक्रियत्वम् एतस्य किं तात्पर्यं वर्तते? यथा भाष्यकारः कथयति न तुल्यक्रियग्रहणे समानक्रियत्वम् अभिधीयते। तुल्या समाना क्रिया यस्य सः तुल्यक्रिया इति तु विग्रहः भवितुमर्हति। भाष्यकारः कथयति एवं न, तुल्यः समाना क्रिया यस्य सः तुल्यक्रिया एवं एतस्य विग्रहः न वक्तुं शक्यते। समान क्रिया इति शब्दस्य भवति समाना साधारणा क्रिया यस्य इति समान क्रिया, साधारण क्रिया, साधारण समान क्रियत्वं नाम साधारण क्रियत्वम् इति अर्थः भवति। एतत् तुल्यक्रियग्रहणादेव लभ्यते, अन्यथा कर्मवत् कर्मणा इत्येव कथयेत्। यस्मिन् कर्मणि कर्तृभूः तद्वत् क्रिया लक्ष्यते इति तत्र
यस्मिन् सादृश्यवाची अत्र तुल्य शब्दः आश्रियते इत्यर्थः। अत्र तुल्य शब्दः सादृश्यवाची समानवाची नास्ति इत्यर्थः। अत्र तुल्य शब्दः समानवाची नास्ति अपितु सादृश्यवाची। तुल्या सदृशा क्रिया यस्य सः तुल्य क्रिया एव रूपेण तस्य अर्थः भवति। अतएव अत्र कर्तृभूतेपि यस्मिन् कर्मणि कर्तृभूतेपि तद्वत् क्रिया लक्ष्यते इति कथनं वर्तते। अत्र कर्तृभूत इत्यत्र ची प्रत्ययः विकल्पेन अत्र प्रतिपादितः वर्तते। कर्तृभूत अर्थात् ची विकल्पेन विधानात् अत्र ची प्रत्ययस्य स्वरूपं नास्ति, किन्तु कर्तरि अर्थः तस्य तथा भवति। अथवा अत्र एतस्य व्याख्यानं कैयटः करोति। अथवा भूप्राप्तौ इत्यस्य आधृषाद्वा णिचः विधानात् रूपमेतत्। आधृषाद्वा इत्यनेन भूप्राप्तौ इत्यस्य भूप्राप्तौ इति यः धातु तस्य आधृषाद्वा इति णिचः यन्तात् अत्र विकल्पनात् अत्र रूपं भूतम् इति रूपं वर्तते। तेन कर्तृभूतं कर्तृत्वं प्राप्तम् इत्यर्थः। अर्थात् कर्तृभूत इत्यत्र तत्र अर्थद्वयं भवति, व्याख्यानद्वयं। तो अकर्ता कर्तृभूतः अकर्ता कर्ता इति संजातः इति कर्तृभूतः एव रूपेण तत्र ची विधानात् तथा स्वरूपं निष्पद्यतेन कर्तरि सम्पन्नः इत्यर्थः भवति। अथवा भूप्राप्तौ इति तत्र आदिशाद्वै ईष्णो च विधानात् तद्रूपं वर्तते, तेन कर्तृभूतः कर्तृत्वं प्राप्तः इत्यर्थः भवति। वृत्तिविषये कर्तृशब्दः कर्तृत्वे अर्थे वर्तते। तो कर्तृकर्मावस्था भेदाच्च एकस्या अपि क्रियायाः भेदाश्रयं सादृश्यम् उपपद्यते। तो कर्तृस्था या क्रिया कर्मस्था या क्रिया, तो कर्तृकर्मस्था भेदाच्च एकस्यापि क्रियायाः भेदाश्रयं तत्र सादृश्यम् उपपद्यते। कर्मण इत्यत् कथनं वर्तते। स्वकर्मणा तुल्यक्रिया कर्ता कर्म भवति इति यः मूलग्रन्थः वर्तते तस्य व्याख्यानं विदधाति यत्र कैयटः। कर्मस्थया क्रियया कर्मणा इत्यस्य अवर्थः भवति कर्मस्थया क्रियया साध्य साधनयोः अत्यन्त भेदात् तुल्यत्वात् समवात् कर्मस्थया क्रियया कर्म शब्देन उच्यते। तो साध्य साधन अत्यंत भेदः भवति। तो भेद अत्यंत भेदस्त्वात् तत्र तुल्यत्वं न सम्भवति। तुल्यत्वं कुत्र भवति? सादृश्यं किञ्चित् स्थले भेदः किञ्चित् स्थले अभेदः तादृशसादृश्यम् आदाय तत्र तत्स्वरूपं सिद्ध्यति। तो अत्र तुल्यत्वात् कर्मणा अत्यंत भेदात् तुल्यत्वं कर्मस्थया कर्मस्था या क्रिया कर्म शब्देन उच्यते। भवति हि अत्र तादस्यात् ताच्छब्दं यथा मञ्चः क्रोशन्ति इति। अत्र कर्म शब्देन कर्मस्था क्रिया लक्ष्यते यथा मञ्चः क्रोशन्ति मञ्चस्थाः बालकाः अत्र गृह्यन्ते तथैव अत्रापि तत्र कर्मस्था कर्मवत् कर्मणा इत्येन कर्मस्थया क्रिया इत्यर्थः भवति। तत्र पचति ओदनम् इत्यत्र कर्तृकर्म व्यापारयोः अत्यंत भेदात् कर्तृव्यापारः भिन्नः कर्म व्यापारः भिन्नः तत्र सादृश्याभावः वर्तते, अतः कर्मद्भावः न भवति। लूयते केदारः स्वयम् इत्यत्र केदारस्य द्विधा भवन लक्षणा कर्मस्थायां यादृशी क्रिया तादृशे कर्तृवस्थायां। लूयते केदारः सम्यक् लवनं नाम द्विधा भवन। लूयते केदारः स्वयमेव केदारस्य द्विधा भवन लक्षणा कर्मस्थायां तत्र यादृशी क्रिया वर्तते तत्र कर्तृवस्थायाम् अपि तथैव स्वरूपं वर्तते। अतः अत्र कर्मद्भावः भवितुम् अर्हति। एवं भूतः विचारः कश्चन कैयटेन अत्र प्रकटितः वर्तते। एवमेव अत्र अग्रे विचारयन् तत्र भाष्यकारः ततः पूर्वम् अत्र वार्तिककारः कथयति कर्मवद् अकर्मकस्य कर्ता इति वदति। तात् अकर्मकस्य कर्ता कर्मवद् भवति इति वक्तव्यम्। अकर्मकस्य
अकर्मकस्य धातोः यः कर्ता सकर्मवद्भावं लभते इति कथनीयम्। किं प्रयोजनमित्यस्य वर्तते? सकर्मकस्य कर्ता कर्मण्माभूत्, सकर्मकस्य यः कर्ता वर्तते सः कर्मवद्भावं लभेति। एतदर्थम् एतत् प्रयोजनं वर्तते। भिद्यमानः कुसूलः पात्राणि भिनत्ति इति। भिद्यमानः कुसूलः पात्राणि भिवन्ति। अत्र पात्राणां विद्युधा भवनं कुसूलस्यापि, अतः अत्र कर्मवद्भावः कथनीयः। एवम् अत्र विचारः प्रस्तावितः। तदा उच्यते तथा कर्मवत् कर्मदृष्टश्चेत् समानधातु, तथा कर्मदृष्टश्चेत् समानधातु इति वक्तव्यम्। अर्थात एवं रूपेण यत्र कर्म दृष्टा भवति कुत्र भवति? समानधातु विषये भवति। इयमाभूत् पचति ओदरं देवतः राध्यति ओदनं स्वरोदनं स्वयमेव। अत्र तु न भवेत्, अत्र भिन्न धातु स्वरूपं वर्तते, समान धातु स्वरूपं नास्ति इति कृत्वा अत्र न प्रवर्तते। एवं अत्र अग्रेपि भूयान् विचारः वर्तते, किन्तु तस्य विचारस्य तत्र अधिकस्य सत्त्वात् नैव सः विचारः सम्यक्तया तत्र व्याख्यातो न स्यात् इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।